मे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् हस्तेषु अर्घ्यानि समर्पयामि भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। मुखे शुद्ध आचमनीयानि समर्पयामि। आपः पुनन्द पृथिवी भूता पुनात्मा पुनन्द ब्रह्मणस्पतिर्ब्रह्मा भूता पुनात्मा। मुखे शुद्ध आचमनीयानि समर्पयामि। अत शुद्धोदक स्नानानि समर्पयामि। आपो हिस्तामयो भुवस्तानमूर्जे दधातना महीरनाय सक्षसे यो वशिवतमो रसः तस्य वाजयते हनः उशतीरिव मातरः तस्मादरङ्गमामवो यस्य क्षया यजिन्वद आपो जनयदाचनः। स्नानानि समर्पयामि। स्नानानन्तरशुद्ध आचमनीयानि समर्पयामि। अभिवस्त्रार्थे अक्षतानि समर्पयामि।